हिरण्य ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्चं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषताम् कासोऽस्मिता हिरण्यं प्राकारां माद्रां ज्वलन्तीं तृप्तां तपर्यन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्य अलक्ष्मीः उपेतुं मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासां मलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्णोद्मे गृहात् गन्धद्वारां दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियम् मनसा काममाकुन्तीं वाच सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयता यशाः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चित्किलित वसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्राय पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिणमीं लक्ष्मीं जातवेदो आवह आद्राय कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान विन्देयं पुरुषानहम्